कारासनगर्भितानलशिखां सौः क्लीं कलां बिभ्रती सौवर्णाम्बरधारिणीं वरसुधाधौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाणिमङ्कुशधरां स्रग्भूषितामुज्ज्वला गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणी अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्यऋषिः दैवी गायत्री छन्दः सात्विक ककार का का भट्टारकपीठस्थिता का कामेश्वराङ्गनिलया महाकामेश्वरी श्रीललिता परा भट्टारिका देवता ऐं बीजं क्लीं शक्तिः सौः मम खड्गसिद्ध्यर्थे जपे विनियोगः मूलमन्त्रेण षडङ्गन्यासं कुर्यात् ध्यानम् आरक्ताभां त्रिनेत्रामरुणिमवसनां रत्नताटङ्करम्यां हस्ताम्भोजैः सपाशाङ्कुशमदनधनुस्सयकैर्विस्फुरन्ती आपीनोत्तुङ्गवक्षोरुहयुगविलुठत्तारहारोज्ज्वलाङ्गीं ध्यायेदम्भोजहस्तामरुणिमवसनामीश्वरीमीश्वराणां लमित्यादि पञ्चपूजाम् कुर्यात् यथा शक्तिमूलमन्त्रं जपेत् ॐ ऐं ीं ऐं क्लीं सौः ॐ नमस्त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्दे भेरु वह्निवासिनी महावज्रेश्वरी शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले चित्रे महानित्ये परमेश्वर परमेश्वरी मित्रेशमयी षष्ठीशमयी उड्डीशमयी चर्यानाथमयी लोपामुद्रमयि अगस्त्यमयि कालतापनमयि धर्माचार्यमयि मुक्तकेशीश्वरमयि दीपकलानाथमयि विष्णुदेवमयि प्रभाकर देवमयि तेजोदेवमयि मनोजदेवमयि कल्याणदेवमयि वासुदेवमयि रत्नदेवमयि श्रीरामनन्दमयी अणिमा सिद्धे लघिमा सिद्धे महिमा सिद्धे ईशित्वसिद्धे वसित्वसिद्धे प्राकाम्यसिद्धे भुक्तिसिद्धे इच्छासिद्धे प्राप्तिसिद्धे सर्वकामसिद्धे ब्रह्मी महेश्वरी कौमारी वैष्णवी वाराही महेन्द्री चामुण्डे लक्ष्मी सर्व सर्वोभिणि सर्वविद्राविणी सर्वाकर्षिणी सर्ववशङ्करी सर्वोन्मादिनी सर्वमहाङ्कुशे सर्वखेचरी सर्वबीजे सर्वयोने सर्वत्रिखण्डे त्रैलोक्यमोहन प्रकटयोगिनी कामाकर्षिणि बुद्ध्वाकर्षिणी अहङ्काराकर्षिणी शब्दाकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गन्धाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी अनङ्ग कुसुमे अनङ्ग मेघले अनङ्गमदने अनङ्ग मदनातुरे अनङ्गरेखे अनङ्गवेगिनी अनङ्गकुशे अनङ्गमालिनी सर्वसंक्षोभणचक्रस्वामिनी गुप्तरयोगिनी सर्वसंक्षोभिणि सर्वविद्राविणि सर्वाकर्षिणी सर्वाह्लादिनी सर्वसम्मोहिनी सर्वस्तम्भि सर्वजृम्बणी सर्ववशङ्करी सर्वरञ्जनी सर्वोन्मादिनी सर्वार्थसाधिके सर्वसम्पत्ति सर्वमन्त्रमयी सर्वद्वन्द्वक्षयङ्करी सर्वसौभाग्यदायक चक्रस्वामिनी सम्प्रदाययोगिनी सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करी सर्वमङ्गलकारिणी सर्वकामप्रदे सर्वदुःखमोचनी सर्वमृत्युप्रशमनि सर्वविघ्ननिवारिणी सर्वाङ्गसुन्दरी सर्वा सर्वसौभाग्यदायिनी सर्वार्धसाधकचक्रस्वामिनि कुलोत्तीर्णयोगिनी सर्वज्ञे सर्वशक्ते सर्वैश्वर्यप्रदायिनी सर्वज्ञानमयी सर्वव्याधिविनाशिनी सर्वाधारस्वरूपे सर्वपापहरे सर्वानन्दमयी सर्वरक्षाकरस्वरूपिणी सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनी निर्भययोगिनी वशिनि कामेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौळिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी बाणिनी चापिनी पाशिनी अङ्कुशिनी महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी महाश्रीसुन्दरी सर्वसिद्धिप्रदचक्रस्वामिनी श्रीमहाभट्टारके सर्वानन्दमयचक्रस्वामिनी परापररहस्ययोगिनी त्रिपुरे त्रिपुरे त्रिपुरसुन्दरी त्रिपुरवासिनी त्रिपुरा श्रीः त्रिपुरमालिनी त्रिपुरासिद्धे त्रिपुरान्तके महात्रिपुरसुन्दरी महामहेश्वरी महा महा महामहाराज्ञी महामहाशक्ते महामहागुप्ते महामहाज्ञप्ते महामहानन्दे महामहास्कन्दे महामहाशये महामहाश्रीचक्रनगरसाम्राज्ञी नमस्ते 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 एषा स्मृमति श्रृमतिमात्रतः अग्निवातमहाक्षोभे राज्ञा राष्ट्रस्य विप्लवे लुण्ठने तस्कर भये सङ्ग्रामे सलिलप्लवे समुद्रयाननिक्षोभे भूतप्रेतादिके भये अपस्मारज्वर व्याधि मृत्युक्षामादिजे भये चाकिनी पोतनायक्ष रक्षः कूष्माण्डजे भये मित्रभेदे ग्रहभये व्यसनेष्वाभिचारिके अन्वेष्वपि च दोषे च माला मन्त्रम् स्मरेन्नरः तादृशम् खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादिश महाद्वीप, सम्राट् भोक्ता भविष्यति सर्वोपद्रविनिर्मुक्तः साक्षाच्चिन्नमयो भवेत् आपत्काले नित्यपूजा विस्तरात् कर्तुमारभेत् एकवारं जपध्यानं सर्वपूजाफलं लभेत् नवावरण ललिताया महौजसः एकत्र गणनारूपो वेद सर्वाङ्गमरहस्यार्धः स्मरणात्पापनाशनी ललिताया महेशान्या मूला विद्या महीयसी नरवस्यं नरेन्द्राणां वस्यं नारीवशङ्करम् अणिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनं तत्तदावरणस्थायी देवतावृन्दमन्त्रकम् मूला परं गुह्यं परं धाम प्रकीर्तितं शक्तिमाला पञ्चध्यासा शिवमाला च तादृशी तस्माद् गोप्यतराद् गोप्यं रहस्यं भुक्तिमुक्तिदम्